वरुतिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो दृष्णवे च प्रमृषाय च नमो निखङ्गिणे चेकुदिमते च नमस्तीक्ष्णे खवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः सुध्याय च पद्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वेशन्ताय च नमः कूप्याय च वड्याय च नमो वीर्याय च तव्याय च नमो मेघ्याय च विदित्याय च नमो वर्ग्याय च नमो वात्याय च रेग्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नमो उग्राय च भीमाय च नमो ग्रीवदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयोय च भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पाजाय च वाजाय च नमः प्रतरणाय च उत्तरणाय च नमः दीर्घ्याय च कूल्याय च नमः शप्याय च वेद्याय च नमः सिगद्याय च प्रवाजाय च नमः किगुं शिलाय च क्षणाय च नमः कपटिनि च पुलसे च नमः हिरण्याय च प्रपद्याय च नमो प्रद्याय च गोष्ठ्याय च नमः सल्प्याय च गेजाय च नमो हृदयाय च निवेप्याय च नमः काट्याय च वरिष्ठाय च नमः शुष्क्याय च हृदयाय च नमः पाकुंसव्याय च रजस्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमो दुर्गणाय च विघ्नदे च नमः अगिदते तप्रगिदने च नमः इकुकृद्भ्यो धनुकृद्भ्यो च वो